धत्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं धत्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारः अवश्रोतारम् अवधातारम् अवदातारम् अवानुजानमवशिष्यम् अवपश्चात्साहात् अवपुरस्ताहात् अवोत्तरासाहात् अवदक्षिणासाहात् अवचोद्धासाहात् धराचात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं ब्रह्ममयः त्वं सच्चिदानन्द अद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं विज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्त्वो जायते सर्वं जगदिदं त्वत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो अनिलो नभः त्वं चत्वारि वा पदानि त्वं भुजत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वम् अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्तु गणादि पूर्वमुच्चार्य वर्णानि तदनन्तरम् अहं स्वारः परतरः साध्येनुरसितं कार्येण शुद्धम् एतत्तव मनुस्वरूपं लकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारास्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्तन्धानम् संहितासन्धेः सैषा गणेशे विद्या गणकर्षेः निक्षब्दायत्रे छन्दः श्रीमहागणाधिपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिं प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं गम्भोदरं सूर्पसुगन्धं रक्तवासनं जन्तनं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आव्यद्भूतं च सृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगे योगिनां वरः ॐ नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते हस्तुलम्बोदराय एकदन्ताय
Jnaninasene, Sivasutaya, Sri Bhagavamurtaye Namo Namaha. Hari Om Keshavaya Svaha. Yeah, God.
Oh,
Yeah.
Yeah.
Thank you.
Yeah.
swaha. Om Aim Klim Saoha Vada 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 Swaha Vada Vada Namaha. Yes, Namah Devi.
sam mai medam mai pedam mai agnisse dodatu mai medam mai pedam mai indra indriyam dodatu mai medam mai pedam mai surya rajo dodatu manasso ketanaye Swastina Indra Vrutasya Vah Swastina Pusha Vishwaveda Swastina
Logan.